त्वयि विहरणलोले बालजालै प्रलम्बप्रमदनसविलम्बे धेनव स्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैक्षिकाख्यमेषां बभूवुः अनधिगतनिदाघ क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णाः ऊष्मलग्रीष्मताप प्रसरविसरदम्बस्याकुलास्तम्भमापुः तदनु सहसहायैः दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमाणेतुमारात् त्वयि गतवतिः सर्वदोऽग्निर्जृम्भे सकलहरिदिदीप्ते घोरबाङ्कारभीमे शिखिनिविगतमार्गाः अर्धदग्धा इवार्ताः अहः भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगदास्त्वां तापहर्तारमेकम् अलमलमधिभिद्य सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु तव दहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्त बाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुदिभिरुदिदहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरपाडलादिप्रसवनिकरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजनवदन्तः पङ्कमुच्छोषयन्तं तव भुजवदुदन्दत् भूरितेजप्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका कागुभिस्तोत्रकारी पुटकुडजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदधनुबेजे देवगोवर्धनोऽसौ अथ शरतमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।